हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 32तमं दिनम्। अत्र अग्रिमं सूत्रं वर्तते अवङ् स्फोटायनस्य। अत्र पदद्वयं वर्तते, अवङ् अनन्तरं स्फोटायनस्य इति पदद्वयं तत्र वर्तते। अनन्तरम् अत्र इकोनिचि इत्यस्मात् अचि प्रकृत्यान्त पादमव्यपरे इत्यस्मात् प्रकृत्या पुनः सर्वत्र विभाषा गोः इत्यस्मात् विभाषा तथा गोः पुनः एङ्गः पदान्तात् अति इत्यस्मात् एङ्गः तथा पदान्तात् एतानि पदानि तत्र अनुवर्तन्ते। अत्र एकं स्मर्तव्यम्, अत्र अति इत्यस्य अनुवृत्तिः नास्ति। अत्र पूर्वं सर्वत्र विभाषा गोः इत्यत्र अति इत्यस्य अनुवृत्तिः अस्ति, परन्तु अत्र अति इत्यस्य अनुवृत्तेः निवृत्तिः, अतः अत्र अति इत्यस्य अनुवृत्तिः नास्ति। पुनः अत्र अधिकारः संहितायाम् इति अधिकारः प्रवर्तते। अनन्तरम् एतद् विधिसूत्रम् अत्र अनुवृत्तिसहितं पदान्तात् गोः अचि अवङ् विभाषा स्फोटायनस्य। एवम् इदानीम् एकवारं विस्तरेण अग्रे पश्यामः। अत्र किम् उच्यते अवङ् इति चेत् तत्र अवङ् इति आदेशः कश्चन। पुनः स्फोटायनस्य, अत्र स्फोटायनः इति कश्चन वैयाकरणः, इत्युक्ते तस्य वैयाकरणस्य मते गोशब्दस्य अवङ् आदेशः भवति इति उच्यते। इत्युक्ते सर्वैः इति न। अत्र एकं स्मर्तव्यं, यत्र यत्र कस्यचित् अन्यस्य वैयाकरणस्य नाम शास्त्रे दृश्यते अथवा सूत्रेषु दृश्यते, तेन सूत्रेण विहितं कार्यं वैकल्पिकं भवति। यत्र यत्र सामान्यं कार्यं यत्र यत्र सूच्यते तत्र यस्य कस्यापि तत्र नाम न लिख्यते पाणिनिना। यदि यत्र कुत्रापि पाणिनिना कस्यचित् वैयाकरणस्य नाम लिख्यते, तेन किं ज्ञायते? तस्य वैयाकरणस्य मतेन एतत् कार्यं साधु भवति इति अत्र अर्थः। तेन किम् उच्यते? तत्र विकल्पेन तत् कार्यं करणीयम् इति अर्थः। अतः अत्र किम् उच्यते? विकल्पेन अत्र अवङ् आदेशः गोशब्दस्य भवति इति ज्ञायते। अत्र एतत् सूत्रं सर्वत्र विभाषा गोः इत्यस्मात् परं विद्यते। इट्स् इमिडियेट् नेक्स्ट् सूत्रम्। अत्र किम् उच्यते? यत्र यत्र सर्वत्र विभाषा गोः इत्यस्य कार्यं भवति, तत्र सर्वत्र अवङ् इति आदेशः विकल्पेन भवति इति अत्र अर्थः। कस्य मते? स्फोटायनस्य मते। इदानीं किञ्चित् अधिकं चिन्तनीयमस्ति। अत्र अवङ् इति वर्तते, अत्र अवङ् इति आदेशः वर्तते। इदानीम् अत्र अवङ् इत्यस्य किञ्चित् विवरणं तत्र आवश्यकम्। एतत्तु आदेशः इति ज्ञातं। सः आदेशः तत्र कथं विधीयते इति वयम् एकवारं पश्यामः। ततः परं पुनः अत्र आगत्य सूत्रम् अनुवर्तयामः। तत्र पुनः सूत्रस्य उदाहरणानि वयं पश्यामः। अस्तु, इदानीम् अत्र अवङ् आदेशः कथं प्रवर्तते इति ज्ञातुं तत्र किञ्चित् अधिकम् अस्माभिः ज्ञातव्यं वर्तते। अत्रैव तत्र उपसूत्राणि भवन्ति। तत्र वयम् आदेशविधानम् एकवारं ज्ञात्वा पुनः सूत्रं वयं प्रविशामः। अस्माभिः ज्ञातं पूर्वम् आदेशः इत्युक्ते स्थानी कश्चित् भवति, स्थानिनः स्थाने आदेशः भवति। इत्युक्ते शत्रुवत् आदेशः इति वयं श्रुतवन्तः। इत्युक्ते यथा शत्रुः आगत्य स्थानस्य आक्रमणं करोति, तद्वत् आदेशः स्थानिनः स्थानस्य आक्रमणं करोति। उदाहरणमेकं पश्यामः। अत्र कश्चित् स्थानी अस्ति। अत्र स्थानिनः स्थाने आदेशः भवति। इत्युक्ते अन्तिमरूपे स्थानी नैव तिष्ठति इति अर्थः। अथवा नैव तिष्ठति इति चेत् नैव श्रूयते इति शब्दशास्त्रे। तत्र स्थानी नैव श्रूयते।
अत्र आदेशः एव अन्तिमरूपे श्रूयते। एतद् अस्माभिः एतावत्पर्यन्तं दृष्टम्। उदाहरणम् इको एनचि इत्यत्र इक् स्थाने यण आदेशः भवति इति दृष्टवन्तः। तत्र सुधी उपास्यः इत्यत्र इकारस्य यकारादेशः, अतः इकारस्य स्थाने तत्र यकारः आदेशः भवति। तेन इकारः अन्तिमरूपे नैव श्रूयते, यकारः एव तत्र श्रूयते। अतः आदेशः इति चेत् तत्र स्थानिनः आक्रमणं करोति इति तत्र अर्थः। अत्र एकं चिन्तनीयम्, एतावत्पर्यन्तम् अस्माभिः यद्यद् दृष्टं, यत्र यत्र आदेशः दृष्टः तत्र सर्वत्र अपि स्थानी अपि एकाक्षरः, तद्वत् एव आदेशः अपि एकाक्षरः। उदाहरणं सुध्युपास्यः, तत्र सुधी उपास्यः, तत्र स्थानी कः भवति, इकारः एव स्थानी, तत्र सुधी इति स्थानी न, तत्र सुधी इत्यत्र ईकारः एव स्थानी भवति। पुनः तस्मिन् स्थाने विधीयमानः यकारः आदेशः, अतः ईकारः यकारः। तत्र स्थानी अपि एकाक्षरः, तद्वत् एव आदेशः अपि एकाक्षरः। अत्र स्थानी ईकारः अपि एकारः एव अस्ति तत्र, तद्वत् एव तत्र विधीयमानः आदेशः यकारः, सः अपि एकाक्षरः। इदानीं सम्यक् ज्ञातमिति मन्ये। अत्र क्वचित् किं भवति चेत् इदानीं चिन्तयन्तु, यदि स्थानिनि अनेके वर्णाः सन्ति परन्तु आदेशे एकः एव वर्णः अस्ति इति चिन्तयन्तु। अत्र किं भवति, स्थानी अस्ति, आदेशः अपि अस्ति। अत्र स्थानिनि अनेके वर्णाः सन्ति, आदेशे एकः एव वर्णः अस्ति। पूर्वं कथमासीत्, स्थानिनि अपि एकः एव वर्णः, आदेशे अपि एकः एव वर्णः, तत्र क्लेशः नास्ति। साक्षात् स्थानिनः वर्णं निष्कास्य तस्मिन् स्थाने आदेशस्य वर्णं स्थापयामः। अत्र आदेशः अथवा स्थानी यद्यपि तत्र वर्णसमुदायः वर्तते, एतावत्पर्यन्तम् अस्माभिः एकाक्षरं स्थानिनं तथा एकाक्षरम् आदेशमेव वयं दृष्टवन्तः। इदानीं चिन्तयन्तु, यत्र स्थानिनि अनेके वर्णाः भवन्ति परन्तु आदेशे एकः एव वर्णः भवति। इदानीं प्रश्नः स्यात्, अयम् एकः वर्णः कुत्र भवति इत्युक्ते स्थानिनि त्रयः वर्णाः सन्ति, तत्र आदौ आदेशस्य वर्णः भवति वा, मध्ये भवति वा, अन्ते भवति वा, अथवा सम्पूर्णस्य स्थानिनः अयम् आदेशः भवति वा, इत्युक्ते त्रयाणां वर्णानामपि अयम् आदेशः भवति वा, अथवा पृथक् पृथक् भवति वा, अथवा आदौ भवति वा, मध्ये भवति वा, अन्ते भवति वा। इदानीं तत्र क्लेशः वर्तते। यदि एकः एव वर्णः भवति तत्र समस्या एव नास्ति, साक्षात् वयं तस्य वर्णस्य निष्कासनं कृत्वा आदेशवर्णं तत्र स्थापयामः। यत्र यत्र अनेकवर्णाः भवन्ति तत्र क्लेशः भवति अथवा संशयः भवति। अत्रैव नास्ति, अत्रापि पश्यन्तु, यत्र स्थानिनि अनेकवर्णाः सन्ति तद्वदेव आदेशे अपि अनेके वर्णाः सन्ति। अत्रापि प्रश्नः स्यात्, अत्र यथासङ्ख्यं प्रथमस्य प्रथमवर्णः, द्वितीयस्य द्वितीयवर्णः, तृतीयस्य तृतीयवर्णः तथा भवति वा, अथवा प्रतिवर्णं तत्र आदेशस्य त्रयः वर्णाः अपि भवन्ति वा। अत्रापि प्रथमवर्णस्य स्थाने त्रयः वर्णाः, द्वितीयवर्णस्य स्थाने त्रयः वर्णाः, तृतीयवर्णस्य स्थाने त्रयः वर्णाः, अथवा आदौ एव त्रयः वर्णाः अथवा अन्ते एव त्रयः वर्णाः, अथवा कथं तत्र कार्यं करणीयम्, एतादृशसन्देहः अस्माकं बुद्धौ भवति। प्रायशः इदानीं प्राथमिकानां स्तरे किमर्थम् एतादृशं चिन्तनं क्रियते इति भवन्तः चिन्तयेयुः, परन्तु शास्त्रे एतादृशमेव चिन्त्यते। अत्रापि पश्यन्तु, अत्र स्थानिनि एकः एव वर्णः अस्ति,
अत्र आदेशे वर्णत्रयमस्ति। अत्र कः वर्णः अत्र स्थानिनी भवति अथवा वर्णत्रयमपि तत्र एकस्य वर्णस्य स्थाने वर्णत्रयमपि भवति वा अथवा त्रिषु वर्णेषु एकः कोऽपि एकः वर्णः एव तत्र भवति वा इति प्रश्नः अत्रापि आयाति। अतः यत्र समस्या नास्ति इति चेत् तत्र यत्र यत्र एकाक्षरः भवति आदेशः तथा स्थानि तत्र समस्या नास्ति, परन्तु यत्र एकस्य स्थानिनः वा आदेशस्य वा अनेकवर्णत्वं भवति तत्र समस्या अवश्यं भवति। इदानीं अत्र का समस्या इति ज्ञातम् इति मन्ये। इदानीम् अत्र परिष्कारः कथम्, अत्र कः परिष्कारः दीयते इति चेत् अत्र पाणिनिना एव परिभाषासूत्ररूपेण तत्र एतादृशेषु स्थलेषु कीदृशं कार्यं करणीयम् इति उक्तम्। तानि वयं क्रमशः पश्यामः। अस्तु, धन्यवादः। वयम् अग्रिमकक्षायां मिलिष्यामः।